नक्षत्रनेमिरनक्षत्रे क्षमक्षामः समीरणः यज्ञयुज्यो महेजश्च क्रतुसत्सतां गतिः सर्वदर्शी भूतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमतः सूक्ष्मः सुघोषः सुपदस्फुरः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सलो वत्सलो वत्सेरति अनिरुद्धो प्रतिहतः प्रद्युम्नो भितविक्रमः कालनेमिनिहावीरः शौरेशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देश्य पूर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यस्तव प्रियस्तोत्रम् सुधिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुनेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासश्रियामुनः भूतावासो वासुदेवः सर्वासु निरयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्वित्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकः सवक्तकिं यत्तत्पदनमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गजे वीरः विषमः शून्यो धृताशीलश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकगृह सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेजोरुषो द्विविधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः
कृतकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्लोचनः अर्को वाजसनशृङ्गे जयन्तः सर्वविद्यये सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृताशो मृतोः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुनिश्शत्रुतापनः न्यग्रोधो दुर्मरोऽश्वत्थश्चानूराग्निशूदनः सहस्रार्ची सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नभोचिन्यो भयकृद्भयनाशनः अनुग्रहः कृशस्तूलो गुणवृन्निर्गुणो महान् अकृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारवृत्तदितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डोदमयितातमः अपराजितः सर्वसो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मः